बोलो गजानंद गणपति महाराज की जय। लक्ष्मी नारायण भगवान की, महाकाल महाराज की जय। हरसिद्धि मात की, काल भैरव महाराज की जय। चिप्रे मात की जय। नमः पार्वती पतये हर हर महादेव हर। आरोग्यं क्षेमं कल्याणं निर्विघ्नेन शुभं भवतु त्रिराजमनम्। ओम केशवाय नमः स्वाहा, ओम नारायणाय नमः स्वाहा, ओम माधवाय नमः स्वाहा, ओम गोविंदाय नमः इति हस्तौ प्रक्षाल्य पवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवाय स्मरेत् पुण्डरीकाक्षं समाय अभ्यन्तरः सर्वौ शुचिः। स्वस्ति न इन्द्रो वृद्धशरवाः, स्वस्ति न पूगा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः, स्वस्ति नो बृहस्पतिर्दधातु, स्वस्ति स्तुया विनाशाख्या धर्मकल्याणवृद्धिदा विनायकप्रिया नित्यं त्वां च स्वस्तिं ब्रुवन्तु नः। हस्ते जलमादाय जलस्थलचित्तशुद्ध्यर्थे श्रद्धापूर्वक शान्तिसुक्तमन्त्रपाठं च महं करिष्ये। हरिः ॐ। भद्रं कर्णेभिः शृणुयामदे, भद्रं पश्येमाक्षव्रजजतराः स्थिरैरङ्गैस्तुष्टो वाग्गोषस्तनो विर्व्यशेमहित् वैदञ्जदायुः शतमिन्नु शरदो अन्तिदेवाजरा नश्चकराजरसन्तनूनां पुतरासो यत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्धोः अतिदृद्यौरदितिरन्तरिक्षमदितिर्माता सपिता सपुतरः विश्वे देवा अदितिः पञ्चजना अतिदृजातमतिदृजनितवम् द्यौः शान्तिरन्तरिक्ष शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि जतो यतः समीहसे ततो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु सकलो भद्रवशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरन्दराभ्यां नमः। मातापितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। एतत् कर्मप्रदानाय सांगाय सपरिवाराय सायुधाय शक्तिकाय सवाराय भगवते श्री अनन्तादिनवनागेभ्यो नमः। सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। पुण्यं पुण्याहं दीर्घमायुरस्तु भवन्तो ब्रुवन्तो पुण्यं पुण्याहं दीर्घमायुरस्तु निर्विघ्नमस्तु। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो धूम्रकेतुर्गणाध्यक्षो बालचन्द्रौ गजाननः। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्। अभीप्सितार्थसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वकार्येषु नास्ति तेषाममङ्गलं। येषां हृदयस्थो भगवान् मङ्गलायस्तनौ हरिः तदेव लगनं शुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्द्यवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो तत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्दुवानीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनः पर्युपासते तेषापि नित्याभियुक्तानां योगक्षेमं वहाम्यहं। स्मृतिसकलकल्याणं भाजनं यत्र जायते पुरुषं तपजं नित्यं भजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रयस्त्रीभुवनेश्वर देवादिसन्तुना सिद्धिं ब्रह्मेशा न जनार्दन। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं
वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरमे देव सर्वकार्येषु सर्वदा श्रीमन्महागणाधिपतये नमः शरणारविन्देषु नमस्कारान् समर्पयामि संकल्पः मतलब आपसे ओम दिद्रविषुडुस्तधावरो नक्षत्रं विषुडुरेव च योगश्च करणं चैव सर्वं विष्णुमयं जगत् ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य श्रीब्राह्मणोन्नी द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भारतवर्षे भारतखण्डे जम्बूद्वीपे रामक्षेत्रे परशुरामाश्रमे दण्डकारण्यदेशे श्रीगोदावर्याः पश्चिमदिग्भागे श्रीवल्लवनाब्धेरुत्तरे तीरे शालिवाहनशके बौद्धावतारे प्रभवादि षष्टिसंवत्सराणां मध्ये अस्मिन् वर्तमाने उज्जयिनी नामनि नगरे महाकालक्षेत्रे क्षिप्रातटे हरसिद्धिपीठे भगवते श्री क्षिप्रायां तटे भगवते श्री सिद्धेश्वर महादेव सन्निधौ च षष्टिसंवत्सराणां मध्ये अस्मिन् वर्तमाने कालयुक्तनाम्नि संवत्सरे सूर्यदक्षिणायने हेमन्त ऋतौ मासानामुत्तमे मासे मार्गशीर्षमासे शुभे शुक्लपक्षे अद्य पंचम्यां महापुण्यतिथौ अद्य शुभवासरवितायां शुभदिवसनक्षत्रे शुभयोगे शुभकरणे शुभराशिस्ते श्रीसूर्ये शुभराशिस्ते श्रीचन्द्रे शुभराशिस्ते श्रीदेवराजुगुरौ शेषेषु गृहेषु यथायतं राशिस्थानस्थितेषु सत्सु एवं ग्रहगुणगणविशेषेण विशिष्टायां शुभपुण्यतिथौ जजमानस्य अस्वार्थ गोरन्तला हरितासगोत्रोत्पन्नस्य शिल्पा मनीष सरदा कश्यपगोत्रोत्पन्नस्य बोपय्या शिवागोत्रोत्पन्नस्य रानी सुशीला शिवागोत्रोत्पन्नस्य चन्द्रशेखर शिवागोत्रोत्पन्नस्य रञ्जनी शिवागोत्रोत्पन्नस्य कुशांग लेप्चा लासागोत्रोत्पन्नस्य रेषु गुप्ता गंगलगोत्रोत्पन्नस्य देववीरेड्डी प्रशान्तक्रेद्धि कश्यपगोत्रोत्पन्नस्य प्रवीणचन्द्रन सोन विष्णुगोत्रोत्पन्नस्य श्वेताभट्ट अत्रिगोत्रोत्पन्नस्य दीपककोर्टी अत्रिगोत्रोत्पन्नस्य त्विषा कोर्टी अत्रिगोत्रोत्पन्नस्य स्वस्तिकभट्ट अत्रिगोत्रोत्पन्नस्य शिविका जैन बंसलगोत्रोत्पन्नस्य पुष्करमिश्रा कश्यपगोत्रोत्पन्नस्य उत्पलेन्दुसर्कार अनादिगोत्रोत्पन्नस्य निर्णयगोयलगोत्रोत्पन्नस्य दीक्षा अगरवाल गोयलगोत्रोत्पन्नस्य नर्लकान्ति रामाकृष्ण चंद्रेश्वर गोत्रोत्पन्नस्य चंदेश्वर गोत्रोत्पन्नस्य बोल्ला मधु पाला कोला गोत्रोत्पन्नस्य अंबिका बांठिया कश्यप गोत्रोत्पन्नस्य यल्लप्रगड़ा वेंकटेश लक्ष्मी नरसिंह भारतवा यल्लप्रगड़ा वेंकटेश लक्ष्मी नरसिंह वेंकट लक्ष्मी नरसिंह रवितेजा शर्मा भारद्वाज गोत्रोत्पन्नस्य यल्लरगड़ा वेंकटेश यल्लप्रगड़ा है ना यल्लप्रगड़ा वेंकटेश वेंकट लक्ष्मी नागमणि भारद्वाज गोत्रोत्पन्नस्य
भटला में पे भटला पेनुमर्ति राघवेन्द्र शर्मा हरितास गोत्रोत्पन्नस्य भटला पेनुमर्ति वरलक्ष्मी चंद्रिका हरितास गोत्रोत्पन्नस्य प्रणय सात्विक भटला पेनुमर्ति हरितास गोत्रोत्पन्नस्य भार्गवी तन्मयी भटला पेनुमर्थी हरितास गोत्रोत्पन्नस्य दीक्षा गंदला अक्षनतला गोत्रोत्पन्नस्य दिव्यांश गोयल गोत्रोत्पन्नस्य सचिन विष्णु गोत्रोत्पन्नस्य तन्वेषा जतीन पटेल कश्यप गोत्रोत्पन्नस्य वदला प्रशांत कुमार सनातन गोत्रोत्पन्नस्य जोईता बनर्जी सांडिल्य गोत्रोत्पन्नस्य बीजाराम चौधरी गोली वांच परमार गोत्रोत्पन्नस्य नेहा दौला USA शिवा गोत्रोत्पन्नस्य नितिन गुप्ता अत्रि गोत्रोत्पन्नस्य स्वाति नितिन गुप्ता अत्रि गोत्रोत्पन्नस्य पोतु शिवा साई श्री विद्या अल्लापुड़ी गोत्रोत्पन्नस्य हिरेन वीरेंद्र चौकसी कश्यप गोत्रोत्पन्नस्य शमीना पटेल चौकसी कश्यप गोत्रोत्पन्नस्य पौलमी बारिक कश्यप गोत्रोत्पन्नस्य अमित कुमार दे कश्वो गोत्रो उत्पन्नस्य शिवाराम कृष्णारेड्डी गुज्जुला चीलू कनूरी गोत्रोत्पन्नस्य निवेदिता चमाकुरा चिलुकनूरी गोत्रोत्पन्नस्य अभिराम रेड्डी गुज्जुला जिलुकनूरी गोत्रोत्पन्नस्य लक्ष्मी गुज्जुला चिलुकनूरी गोत्रोत्पन्नस्य आश्रिता चेमकुरा अरुटला गोत्रोत्पन्नस्य अदिति गड्डम अरिसला गोत्रोत्पन्नस्य अमित कुमार कात्यायन गोत्रोत्पन्नस्य शिवी श्रीगुप्ता कश्यप गोत्रोत्पन्नस्य कृष्ण कुमार गुप्ता कश्यप गोत्रोत्पन्नस्य मंजु गुप्ता कश्यप गोत्रोत्पन्नस्य यश कुमार गुप्ता कश्यप गोत्रोत्पन्नस्य विजय शंकर गुप्ता कश्यप गोत्रोत्पन्नस्य अमी शैलेश संपत भारद्वाज कश्यप मेष राशि भरणी नक्षत्र जयदीप लोहान कश्यप गोत्रोत्पन्नस्य पद्मप्रिया विश्वामित्र गोत्रोत्पन्नस्य दीप्ति विश्वामित्र गोत्रोत्पन्नस्य प्रीति विश्वामित्र गोत्रोत्पन्नस्य राजगोपालन अथरेया गोत्रोत्पन्नस्य सुमति अथरेया गोथरा गोत्रोत्पन्नस्य नरसिंहन विश्वामित्र गोथरा गोत्रोत्पन्नस्य अभिषेक प्रदीप पावले कश्यप गोत्रोत्पन्नस्य रुद्र अभिषेक पावले कश्यप गोत्रोत्पन्नस्य दीपिकाभिषेक पावले कश्यप गोत्रोत्पन्नस्य अबीर अमोल फिस्के कश्यप गोत्रोत्पन्नस्य वृषाली अमोल फिस्के कश्यप गोत्रोत्पन्नस्य अमोल पांडुरंग फिस्के कश्यप गोत्रोत्पन्नस्य मम यजमानस्य श्रुति स्मृति पुराणोक्त फल प्राप्तिरथम ऐश्वर्याभिवृद्ध्यर्थम अप्राप्तलक्ष्मीः प्राप्त्यर्थम प्राप्तलक्ष्म्याश्चीरकाल संरक्षणार्थम लोके सभाजं राजद्वारे वा सर्वत्र यश विजय भयलाभादिप्राप्त्यर्थम इह जन्मनि जन्मान्तरे वा सर्वत्र दुर्तोपशमनार्थम मम यजमानस्य सभार्यस्य सपुत्रस्य सबान्धवस्य अखिलकुटुम्ब सहितस्य सपशोः समस्त भय व्याधि जरा पीड़ा अपमृत्यु परिहारार्थम आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थम मम यजमानस्य सपरिवारस्य सपुत्रस्य सबान्धवस्य अखिलकुटुम्बसहितस्य सपशोः समस्त भयव्याधि जरा पीड़ा अपमृत्यु परिहारद्वारा आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थम मम यजमानस्य जन्मराशेषकाशाद्ये केचित् चतुर्थ अष्टम द्वादशस्थानस्थितक्रूरग्रहाः शूचैः शूचयिष्यमाणञ्च यत्सर्वारिष्टं तदविनाशद्वारा
एकादशस्थाने स्थितवत शुभफलप्राप्त्यर्थं पुत्रपौत्रादि सन्ततेरविच्छिन्न विद्यार्थं आदित्यादि नवग्रहानुकूलता संसिद्ध्यर्थं इंद्रादि दशदिक्पाल देवता प्रसन्नता सिद्ध्यर्थं आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध ताप उपशमनार्थं धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थं मम यजमानस्य जन्मकुण्डल्यां लग्नकुण्डल्यां गोचरकुण्डल्यां स्थित राहु केतु जनित पीडा उपशमनार्थं मम यजमानस्य जन्मकुण्डल्यां लग्नकुण्डल्यां गोचरकुण्डल्यां स्थित कालसर्पदोष निवारणार्थेन अद्य दिवसे यथासाध्य क्षिप्रायां तटे यथासाध्य पूजनपूर्वक होमकर्मणाञ्चमहं करिष्ये। जाग्रतो दूरमुदैति दैवं ददु सप्तस्या तथैवैति दूरङ्गमं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। तत्रादौदिकलक्षणं शङ्घण्टार्जनं गणपतिस्मरणं करिष्ये। सोमानग्गुसवाराणं क्रेणो ब्रह्मास्मते कक्षीवन्तञ्ज औषिजः अपसरबन्धु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां विरोधेन पूजाकर्मसमारभे यतत्र संस्थितं भूतं स्थानमाश्रित्य सर्वतः स्थानं त्यक्त्वा तु तत्सर्वं यत्र स्तं तत्र गच्छतु। भूतानि राक्षसा वापि ये तिष्ठन्ति केचन ते सर्वेऽप्यवगच्छन्तु पूजाकर्म करोम्यहम् इति मन्त्रैरीशानादि सर्वदिक्षु विकरेत। वामपादेन भूमिं त्रिवारं ताडयेत। उदकस्पर्शः तीक्ष्णदंष्ट्रामहाकाय कल्पान्तदहनोपमं भैरवाय नमस्तुभ्यं नुज्ञान् दातुमर्हसि। ओं उर्वस्व भगवते श्रीकालभैरवाय नमः। ध्यानार्थे शुक्लोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि नमस्कारान् निवेदयामि। अक्षतपुञ्जोपरि कलशं स्थापयेत वरुणम् आवाहयेत। ओं तद्वाजामि ब्रह्मणा वन्दमानस्तजाशास्ते जजमानो हविर्भिः अहेडमानो वरुणेह बोद्युरुषगोदमान आयुः प्रमोखीः। अस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधं सशक्तिकाम् आवाहयामि स्थापयामि। शकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि। पूर्वे ऋग्वेदाय नमः, दक्षिणे यजुर्वेदाय नमः, पश्चिमे सामवेदाय नमः, उत्तरे अथर्ववेदाय नमः, कलशमध्ये पाम्पतये वं वरुणाय नमः इति सम्पूज्य ब्रह्माण्डो जलतीर्थानि करे पृष्ठानि ते रवे तेन सत्येन मे देह तीर्थं देहि दिवाकर। नमो नमस्ते स्फटिकप्रभाय शुश्वेतहाराय सुमङ्गलाय शुभासहस्ताय शासनाय जलाधिनाथाय नमो नमस्ते। पाशपाणि नमस्तुभ्यं पद्मिनी जीवनायक यावद्कर्मतमाप्ति स्यात् तावत्रं सन्निधो भव। आपो इष्टामयो भुवस्तानौरजे दधातन महेरणाय चक्षसे अनेन कृतेन पूजनेन वरुणः प्रीयतान्न मम। सूर्यपूजनम् आकृषेण रजसा वर्तमानो निवेशयन्नमृतं मृत्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्। ओं भूर्भुवस्व कर्मसाक्षिणे सूर्यनारायणाय नमः। ध्यानार्थे शुक्लोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि नमस्कारान् निवेदयामि। ओम आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टानादं भृगुर्वीत पश्चात् घण्टां प्रपूजयेत। घण्टस्थः गरुडाय नमः। ध्यानार्थे शुक्लोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि नमस्कारान् निवेदयामि। शङ्खं चन्द्रार्कदैवत्यं वर्णं चादिदैवतं स्पृष्टे प्रजापतिं विद्याद्दगरे गङ्गा सरस्वती त्रैलोक्यानि तीर्थानि वासुदेवस्य चाज्ञया। शङ्खे तिष्ठन्ति विप्रेन्द्र तस्मात् शङ्खं प्रपूजयेत्। अग्निरेकिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागजम् उपयामगृहीतोऽस्यग्नयेत्वा वर्चस एकतेजो निरग्नयेत्वा वर्चसे पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात्। शङ्खस्थदेवतायै नमः। ध्यानार्थे शुक्लोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि नमस्कारान् निवेदयामि। अनेन कृतेन पूजनेन कर्माङ्गदेवताः प्रीयन्तान्न मम। अथ गणपत्यादिदेवतानाम् आवाहनम्। हरि ओं गणानन्दा गणपतिगुं हवामहे प्रियानन्दा प्रियपतिगुं हवामहे निधीनान्दा निधिपतिगुं हवामहे
वसो मम आहमजानि गर्भदमात्मजासि गर्भदम् ओं भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। ध्यानार्थे आसनार्थे अक्षतानिं समर्पयामि। वर्कमोऽस्मि समानानामुद्यतामिव सूर्यः इमन्तमपि तिष्ठामि जोमाकश्चाभिदासति। सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। पादयोः वाद्यं समर्पयामि। हस्तयोः अर्घं समर्पयामि। मुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गेषु स्नानीयं जलं समर्पयामि। पुनराचमनीयं जलं समर्पयामि। अथ पयैस्नानं पयः पृथिव्यां पयोखदिखुपयो दिव्यन्तरिक्षे पयोदाः पयस्वती प्रदिशः सन्तुमय्यं कामधेनुसमद्भूतं सर्वेषां जीवनं परं पावनै यज्ञहेतुश्च पयस्नानार्थमर्पितं पयस्नानं समर्पयामि। पयस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। शुद्धाचमनीयं जलं समर्पयामि। अथ दधिस्नानम् ॐ दधिकरावणो अकारिघञ्षणोर्षवस्य वाजिनः सुरभिनो मुखाकर्द्वृण आयुग्धुकितारिखत। दधिस्नानं समर्पयामि। दधिस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। शुद्धाचमनीयं जलं समर्पयामि। स्नानशालायां सकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि। पूजयामि। नमस्कारान् निवेदयामि। अथ अभिषेकः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मे सत्यं वच्मे अवत्तं मामवक्तारमवशोतारमवदातारमवधातारं वानूचानमवशिष्यम् अवपश्चात्तात पुरस्तात् उत्तरात्तात दक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मय त्वानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदं तत्तस्तिष्ठति सर्वं जगदं तैलेमेष्यति सर्वं जगदं ते प्रत्येति त्वं भूमिरापो निलो नभः त्वं जगद्वारि वाक्पदानि त्वं गुणत्रियार्तीतः त्वं वस्तात्रियार्तीतः त्वं देहत्रियार्तीतः त्वं कालत्रियार्तीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्र्यात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्णादीं सुदनन्तरं नुस्वारपरतरार्धेन्दुलितं तारेण रुद्धं एतत्त्वनुस्वरूपं ककारः पूर्वरूपं मकारो मध्यमरूपं नुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सुविधा सन्धिः शैषा गणेशविद्या गणकर्षी निजृगायत्री छन्दः गणपतिर्देवता गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं च रहस्तं वाचमङ्कुशधारणं रथं च वरदं मस्ते बिभ्राणं मूषकध्वजं रक्तल्लम्बोदरं सुरभाकर्णकं रक्तवासिनं रक्तगन्धान्लिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमुच्युतं आविर्भूतं च शिष्टादो प्रदेः पुरुषात्परम् एवं ध्यायत्यो नित्यं सुयोगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीयुताय श्रीवरदमूर्तये नमः। मङ्गलमूर्तये नमो नमः। ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। ॐ सर्वेखां वा एकवेदाना गुरुसोदुत्सां सर्वेखां वै नमे तद्वेदाना गुरुसेनाभिकिञ्चति। ॐ शान्तिः सुशान्तिरभवतु। अमृताभिषेकोऽस्तु। सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। वस्त्रोपवस्त्रे समर्पयामि। यज्ञोपवीतं समर्पयामि। गन्धम् ॐ त्वां गन्धर्वाघनौ स्वामिन्द्रस्तां बृहस्पतिः त्वामोखदेशो मो राजा विद्वान्यक्ष्मादमुच्यत। श्रीखण्डं चन्दनं दिव्यं गण्डाद्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनां प्रतिगृह्यताम्ब अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर अलङ्करणार्थ्यक्षतानिं समर्पयामि। आत्मनीयं जलं समर्पयामि। नानापरमलसौभाग्यमङ्गलद्रव्याणि अहिरिव भोगैः व्रजेति बाहुन् जायाहेतिं परिवादमानः हस्तनो विषवावयुना निविदवान् भूमान् भूमाग्मसं परिपात विश्वतः नानापरमलसौभाग्यमङ्गलद्रव्याणि च समर्पयामि। पुष्पं च पुष्पमालां समर्पयामि। ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सर्वरिविरुधः पारैष्णवः माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभु मयार्तानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। पुष्पं च पुष्पमालां समर्पयामि। धूपम् आघ्रापयामि। प्रत्यक्षदीपकं दर्शयामि। अमृतमात्रेण
नैवेद्यं निवेदयामि। ॐ नाभ्या आसीदन्तरिक्षगोषीष्णोर्द्यौः समावर्तता पृथिव्यां भूमृदिशः श्रोत्रार्थथा लोकाम् अकल्पयन्नं सत्येन व्रतेन परिखिञ्चामि अमृतोपस्तरणमसि स्वाहा। धेनुमुद्रां प्रदर्श्य ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि पुनः प्राणदा अपानदा व्यानदा व्रजोदा वरिवोदाः अन्याउस्ते स्मत्तपन्तु हेतजः पावकोऽस्मभ्यग्गो शिवो भव। पुत्राभूषाणां समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि पुनराचमनीयं जलं समर्पयामि। करोदवर्धनार्थे सपुष्पचन्दनं चर्चयामि। एलालवङ्गादिताम्बूलपूगिफल च समर्पयामि। हिरण्यमयदक्षिणां समर्पयामि। जलेन नीराजनं इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं सर्वगणग्गुसुमस्तये आत्मशनि प्रजा शनि पशु शनि लोकशन्यभय शनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्ता जलेन नीराजनं समर्पयामि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर। सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे। अथ प्रार्थयेत ॐ विघ्नेश्वराय वरदाय शुरप्रियाय लम्बोदराय शकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशनपराय गणेश्वराय विश्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तप्रसन्नवरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वस्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायकं लंबोदर नमस्तुभ्यं सततं मोदकप्रियं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुगदेति वरप्रदेति विद्याप्रदेत्यगहरेति च ये स्तुवन्ति तेभ्यो गणेशवरदो भव नित्यमेव। चरणारविन्देषु नमस्कारान् समर्पयामि। अनेन कृतेन पूजनेन यथाध्यानेन यथामिलितोपचारैः द्रव्यैः पूजनाकृतेन कर्मणा सिद्धिबुद्धिसहित श्रीमन्महागणपतिः प्रीयतान्न मम। बोलो गजानन्द गणपति महाराज की जय। आदौ स्वपृतः शुद्धायां भूमौ पञ्चवर्णैस्तण्डुलैर्वाष्टदलकर्णं महिद्यौरिति भूमिं स्पृष्ट्वा महिद्यौः पृथिवी जनहिमञ्जन्यं मिक्षताम्ब पिपृतान्नो भरीमभिः ओखदयति वाङ्क्षित्वा ओखदयः समवदन्त सोमेन सह राज्ञा तस्मै क्रीणोति ब्राह्मणस्तगुं राजन् पारयामसि। आजिग्रकलशं जात्वा विशन्दिन्दवः पुनरुर्जा निवर्तस्वसानः सहस्रं दुक्ष्वोरुदारापयस्वति पुनर्मा विशताद्रैः वरुणस्योत्तम्भनमिति वरुणस्य स्कम्भसर्जनीस्तो वरुणस्य रेतसदन्यसि वरुणस्य रेतसदनमसि वरुणस्य रेतसदनमासीद। त्वाङ्गन्धर्वा इति गन्धान् प्रक्षिपेत त्वाङ्गन्धर्वागनौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोकदेशो मो राजा विद्वान्यक्ष्मादमुच्यत। धान्यमसि दिनो हि देवान् प्राणाय तवो दानाय तवाव्यानाय तव दीर्घामनुप्रसिद्धिमायुके धान् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णात् पाणिना चक्षुखेत्वा महीनां पयोसि जा ओकदिः पूर्वा जाता देवेभ्य श्रीयुगम्बुरामनैनुब्रूण महग्नो शतन्धामानि सप्त च काण्डात्काण्डात्ररोहन्ति परुगः परुक्स्मरि एवानो दुर्वे प्रतनुसहस्रेण शतेन च अश्वतेवो निगदनं वर्णेवो वसति कृत गोबाज इत्किला सतजत्सनवतपूरुकं स्योना पृथिविनो भवानक्षरा निवेशनि जच्छानः शर्म सुप्रताः जाः फलिनीरजा अफला अपुग्बाजाश्च पुग्बिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्द्वग्गो हसः परिवाजपतिः कविरग्निरहव्यान्यक्रमीता ददरत्नानि दाशुके हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत सदाधार पृथिवीन्द्यामुते माङ्कस्मै देवाय हविग विधेम ॐ जुवासुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः तन्दीरासक्कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः पूर्णादर्वीति पूर्णपात्रमुपरिन्यशेत पूर्णादर्वी परापत सुपूर्णा पुनरापत उस्नेव विक्रीडावः इकमूर्जगोशतक्रतो
श्रीश्चते लक्ष्मीश्च पत्न्याम्ब होरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तम् इषणन्निघाणमुम्ब इघाण सर्वलोकम् इघाण तत्त्वाजामीति वर्णमावाय्य पूजयेत तत्त्वाजामि ब्रह्मणा वन्दमानसजा शास्ते जजमानो हविर्भिः अहेडमानो वरुणे अबोद्युरुषग्गो समान आयुः प्रमोकीः अस्मिन् कलशे वर्णं साङ्गं सहपरिवारं सायुधं सशक्तिकाम् आवाहयामि स्थापयामि सकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि नमस्कारान् निवेदयामि ततो कलशाभिमन्त्रणं कलशस्य मुखे विष्णु कंठे रुद्रः समाश्रितः मूले तस्य स्थितो ब्रह्मा मध्ये मातृगणासुतः कुक्षौ तु सागरः सप्त सप्तद्वीपा वसुन्धरा ऋग्वेदो तैजुर्वेदः सामवेदो शतरमणः अङ्गैषा सहितः सर्वे कलशाम्बुषमाश्रिताः अत्र गावित्री सावित्री शान्ति पुष्टिकरी तदा आयान्तु मम शान्त्यर्थं दुरितक्षयकारकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सिन्धिनीं गुरु ब्रह्माण्डो जलतीर्थानि करे पृष्ठानि ते रवे तेन सत्येन मे देह तीर्थं देहि दिवाकर नमो नमस्ते स्फटिकप्रभाय शुश्वेतहाराय सुमङ्गलाय शुभासहस्ताय शासनाय जलादिनाथाय नमो नमस्ते पाशपाणि नमस्तुभ्यं पदमिने जीवनायक पुण्याह वाचनय्यावत्तावत्रं सन्निधो भव अवनिकृतजानुमण्डलः कमलमुकलमञ्जलिं शिरस्याधाय दक्षिणेन पाणिना स्वर्णपूर्णकलशं धारयित्वा आशिषः प्रार्थयते ओं दीर्घानागानद्यो गिरैस्त्रीणि विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तो ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तुं त्रीणि पदाव्यचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तो ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु त्रीणि पदाव्यचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तो ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु ब्राह्मणानां हस्ते सुप्रोक्षितमस्तु ओं शिवापः सन्दु सन्दु शिवा आपः सौमनस्यमस्तु अस्तु सौमनस्यम् अक्षतञ्चारिष्टञ्चास्तु अक्षतमरिष्टञ्च गन्धाः पान्तु सौमङ्गल्यं चास्ति भवन्तो ब्रुवन्तु गन्धाः पान्तु सौमङ्गल्यं चास्तु अक्षताः पान्तु आयुष्यमस्ति भवन्तो ब्रुवन्तु अक्षताः पान्तु आयुष्यमस्तु पुष्पाणि पान्तु शौश्रियमस्ति भवन्तो ब्रुवन्तु पुष्पाणि पान्तु शौश्रियमस्तु पूगीफलानि पान्तु बहुफलमस्ति भवन्तो ब्रुवन्तु पूगीफलानि पान्तु बहुफलमस्तु दक्षिणाः पान्तु बहुदेयञ्चास्ति भवन्तो ब्रुवन्तु दक्षिणाः पान्तु बहुदेयञ्चास्तु दीर्घमायुः श्रेयः शान्तिः पुष्टिः तुष्टिः यशो विद्यावनयो वित्तं बहुपुत्रं बहुधनञ्चायुष्यञ्चास्ति भवन्तो ब्रुवन्तु अस्तु दीर्घमायुः श्रेयः शान्तिः पुष्टिः तुष्टिः श्रीयशो विद्यावनयो वित्तं बहुपुत्रं बहुधनञ्चायुष्यञ्च यं कृत्वा सर्वेदयज्ञक्रियाकरणकरमारम्भाः शुभाः शोभनाः प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा ऋगीयूषामाशिरवचनं बव्रजमदं समनुज्ञातं भवद्भिरुन्यातः पुण्यं पुण्याहं वाचयिष्ये वाच्यतां ब्राह्मणानां हस्ते क्षुक्षतां दद्यात् ते च आशिषो दद्युः भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षभिर्जचित्राः स्थिरैरङ्गैस्तुष्टुवाग्घुषस्तनोभिर्व्यशे वहिते वहितं जदायुः देवानां भद्रा सुमतिर्यजूयतां देवानाग्मुरातिरभिनो निवर्तताम् देवानाग्मुसख्यमुपसेदिमाव्वयं देवान आयुः प्रतिरन्तु जीवसे न तद्रक्षाग्मुसि न पिशाचा शरन्ति देवानां मोजः प्रथमजगुश्चेतद जो विवर्तिदाक्षायणग्मो हिरण्यग्मो सदेवे खुकृणुते दीर्घमायुः समनुखे खुकृणुते दीर्घमायुः दीर्घायुस्तोखदे खनिता स्मैषदवाकनाम्यहम् अतोत्वं दीर्घायुर्भूत्वा शतबलेशाविरोहतात इत्यायुष्यम् आयुष्याभिवृद्धिरस्तु व्रत जप नियम तपः स्वाध्याय क्रतु दया दम दान विशिष्टानां सर्वेषां ब्राह्मणानां मनः समाधीयतां समाहितमनसः स्मः प्रसीदन्तु भवन्तः प्रसन्ना स्मः ततो यजमानो ब्रूयात् ओम शांतिरस्तु शांति पुष्टिरस्तु पुष्टिः तुष्टिरस्तु तुष्टिः वृद्धिरस्तु वृद्धिः अविघ्नमस्तु विघ्नम् आयुष्यमस्तु आयुष्यम् आरोग्यमस्तु आरोग्यं शिवङ्करमास्तु शिवङ्करम कर्म समृद्धिरस्तु कर्म समृद्धिः धर्म समृद्धिरस्तु धर्म समृद्धिः वेद समृद्धिरस्तु वेद समृद्धिः शास्त्र समृद्धिरस्तु शास्त्र समृद्धिः पुत्र समृद्धिरस्तु पुत्र समृद्धिः इष्ट संपदस्तु इष्ट संपदा
अरिष्टनिरसनमस्तु अस्तु अरिष्टनिरसनं यत्पापम् अशुभम् अकल्याणं तद्दूरे प्रतिपदस्तु अस्तु यत्पापं कल्याणम् अकल्याणं तद्दूरं प्रतिहत श्रेयस्तु अस्तु श्रेय उत्तरे कर्मण्यविघ्नमस्तु अस्तुत्तरे कर्मण्यविघ्नमुत्तरोत्तरं हर हर विवृद्धिरस्तु अस्तुत्तरोत्तरं हर हर विवृद्धिः उत्तरोत्तराः क्रियाः शुभाः शोभनाः सम्बध्यन्ताम् उत्तरोत्तराः क्रियाः शुभाः शोभनाः तिथिकरणमुहूर्तनक्षत्रग्रहलग्नसम्पदस्तु अस्तु तिथिकरणमुहूर्तनक्षत्रग्रहलग्नं पात्रे उदकषेकः तिथिकरणमुहूर्तनक्षत्रग्रहलग्नादिदेवताः प्रीयन्तां तिथिकरणमुहूर्तनक्षत्रग्रहलग्नादिदेवताः तिथिकरणे मुहूर्तनक्षत्रे स ग्रहे स देवते प्रीयतां तिथिकरणे मुहूर्तनक्षत्रे स ग्रहे स देवते दुर्गापाञ्चाल्यौ प्रीयतां दुर्गापाञ्चाल्यौ अग्निपुरोगा विश्वे देवाः प्रीयन्ताम् अग्निपुरोगा विश्वे देवाः इन्द्रपुरोगा मृतगणाः प्रीयन्ताम् इन्द्रपुरोगामृतगणाः वशिष्ठपुरोगार्षगणाः प्रीयन्तां वशिष्ठपुरोगार्षगणाः माहेश्वरी पुरोगा उमामात्रः प्रीयन्तां माहेश्वरी पुरोगा उमामात्रः अरुन्धती पुरोगा एकपत्न्यः प्रीयन्ताम् अरुन्धती पुरोगा एकपत्न्यः विष्णुपुरोगा सर्वे देवाः प्रीयन्तां विष्णुपुरोगा सर्वे देवाः ब्रह्मपुरोगा सर्वे वेदाः प्रीयन्तां ब्रह्मपुरोगा सर्वे वेदाः ब्रह्म च ब्राह्मणाश्च प्रीयन्तां ब्रह्म च ब्राह्मणाः श्री सरस्वत्यौ प्रीयतां श्री सरस्वत्यौ श्रद्धा मेधे प्रीयतां श्रद्धा मेधे भगवती कात्यायनी प्रीयतां भगवती कात्यायनी भगवती माहेश्वरी प्रीयतां भगवती माहेश्वरी भगवती रिद्धिकरी प्रीयतां भगवती रिद्धिकरी भगवती पुष्टिकरी प्रीयतां भगवती पुष्टिकरी भगवती तुष्टिकरी प्रीयतां भगवती तुष्टिकरी भगवन्तौ विघ्नविनायकौ प्रीयतां भगवन्तौ विघ्नविनायकौ सर्वाः कुलदेवताः प्रीयन्तां सर्वाः कुलदेवताः सर्वाग्रामदेवताः प्रीयन्तां सर्वाग्रामदेवताः हताश्च ब्रह्मद्विषाताः हताश परिबन्धिनाताः हताश विघ्नकर्तारः हताः शत्रुवा पराभवं यान्तु शत्रुवा पराभवं शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतजः शाम्यन्तु शुभानि वर्धन्तां शुभानि शिवापः सन्तु शिवापः शिवार्तवः सन्तु शिवार्तवः शिवा अग्नयः सन्तु शिवाग्नयः शिवा आहुतयः सन्तु शिवा आहूतयः शिवा ओकदयः सन्तु शिवा ओकदयः शिवा वनस्पतयः सन्तु शिवा वनस्पतयः अहोरात्रे शिवे स्यातां अहोरात्रे शिवे निगामे नः पर्जन्यो वरिकतु बलवत्यो न ओकदयः प्रत्यन्ताञ्जो क्षेमो नः कल्पताम् शुक्रांगारकपति बृहस्पति शनैश्वर राहु केतु सोम सहितादित्य पुरोगा सर्वे ग्राह प्रीयन्तां शुक्रांगारकपति बृहस्पति शनैश्वर राहु केतु सोम सहितादित्य पुरोगा सर्वे ग्राह भगवान् नारायणः प्रीयतां भगवान् नारायणः भगवान् वरजन्यः प्रीयतां भगवान् वरजन्यः भगवान् स्वामी महासेनः प्रीयतां भगवान् स्वामी महासेनः पुण्याः कालान् वाचयिष्ये वाच्यताम् ब्राह्मं पुण्यं हर्यर्च शिष्टुत्पादनकारकं वेदवृक्षो भवन्नित्यं पुण्याहं ब्रुवन्तु नः भो ब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य कालसर्पदोष शान्तिकर्मणः पुण्याहं भवन्तो ब्रुवन्तु कल्याणं भवन्तो ब्रुवन्तु स्वस्तिं भवन्तो ब्रुवन्तु रिद्धिं भवन्तो ब्रुवन्तु श्रीरस्तुति भवन्तो ब्रुवन्तु अस्तु पुण्याहम् अस्तु कल्याणं कर्मरिद्ध्यताम् आयुष्मते स्वस्तिः अस्तु श्रीः मनसः काममाकूतिं वाचः सत्यमशीय पशूनाग्मुरूपमन्यस्य रसो दशः श्रीः श्रयतां महि स्वाहा अस्मिन् पुण्याः वाचने न्यूनातिरिक्तो यो विधिः सौपविष्ट ब्राह्मणानावजना श्री महागणपति प्रसादाच सर्वः परिपूर्णोस्तु अस्तु परिपूर्णः अनेन पुण्याहवाचनेन भगवते श्री नागचन्द्रेश्वरः प्रीयतान्न मम अथाभिषेकः अभिषेके पत्नीवामतः तत्र मन्त्राः पयः प्रेदिव्यां पय ओखदीकुपयो दिव्यन्तरिक्षेपयोधाः पयस्वतीः प्रदिशः सन्धुमर्षं वा सर्वेखां वा एकव्यदाना गुरुसो दत्साम सर्वे कामवे नमे तद्वेदाना गुरुसेनाभिगिञ्जति ओम शान्तिः सुशान्तिरभवतु सर्वारिष्टशान्तिरभवतु सकलोपद्रवशान्तिरभवतु अनेन कृतेन पुण्याहवासना कृतेन कर्मणा भगवते श्री नागचन्द्रे अनन्तादीनवनागाः प्रीयन्तान्न मम कृतस्य कर्मणः सांगदा सिद्ध्यर्थेन मातॄणां पूजनं करिष्ये।
अथ मातॄणां पूजनं करिष्ये। सामान निकालो। ओम भूर्भुवः स्वः गणेशाय नमः। गणेशम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः गौर्यै नमः। गौरीम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः पद्मायै नमः। पद्माम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः सच्चै नमः। सच्चिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः मेधायै नमः। मेधाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः विजयायै नमः। विजयाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः जयायै नमः। जयाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः देवसेनायै नमः। देवसेनाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः सुधायै नमः। सुधाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः स्वाहायै नमः। स्वाहाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः मातृभ्यो नमः। मातृः आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः लोकमातृभ्यो नमः। लोकमातृः आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः धृत्यै नमः। धृतिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः पुष्ट्यै नमः। पुष्टिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः तुष्ट्यै नमः। तुष्टिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः आत्मनः कुलदेवतायै नमः। आत्मनः कुलदेवताम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः श्रियै नमः। श्रियम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः लक्ष्म्यै नमः। लक्ष्मीम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः धृत्यै नमः। धृतिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः पुष्ट्यै नमः। पुष्टिम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः प्रज्ञायै नमः। प्रज्ञाम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः सरस्वत्यै नमः। सरस्वतीम् आवाहयामि स्थापयामि। ओम मनोजूत्रिजुगदामाजस्य बृहस्पतिर्जज्ञामि मन्तनोत्वरिष्टञ्जज्ञो समिमं दधातु विश्वे देवा स इह मादयन्तामों प्रतिष्ठ। षोडशमातृभ्यो नमः। श्रियाद्यावाहित सप्तकृतमातृभ्यो नमः। यजमानस्य कुलदेव्यै नमः। आवाहयामि स्थापयामि प्रतिष्ठापयामि। सुप्रतिष्ठिताः वरदाः भवत। एका वै प्रतिष्ठा नाम यज्ञो यत्रैतेन जजन्ते सर्वमेव प्रतिष्ठितं भवति। षोडशमातृभ्यो नमः। श्रियाद्यावाहित सप्तकृतमातृभ्यो नमः। सुप्रतिष्ठिताः वरदाः भवत। ओम षोडशमातृभ्यो नमः। श्रियाद्यावाहित सप्तकृतमातृभ्यो नमः। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घं समर्पयामि। मुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नानीयं जलं समर्पयामि। पुनराचमनीयं जलं समर्पयामि। अथ पञ्चामृतस्नानं पयोदधिकृतं चैव मधु च शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्। भगवते राजराजेश्वर्यै नमः। पञ्चामृतस्नानान्तरेण शुद्धोदकस्नानं शुद्धाचमनीयं जलं समर्पयामि। वस्त्रोपवस्त्रे समर्पयामि। ओम जुवा सुवासाः परिवीत आगात् सौ श्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः। भगवते राजराजेश्वर्यै नमः। वस्त्रोपवस्त्रे समर्पयामि। आचमनीयं जलं समर्पयामि। गन्धपुष्पम्। ओम विश्वेश्वरीं जगद्धात्रीं स्तुतिसंहारकारिणीं निद्रां भगवतीं विष्णुरतुलां तेजसप्रभु ब्रह्मोवाच तौ स्वाहा तौ सुधा तौ हि वषट्कारस्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः तमेव संध्या सावित्री तं देवी जननी परा तयि तद्धारते विश्वं तयि तुत्सृज्यते जगत् त्वयि तत्पाल्यते देवी तमस्यन्ते च सर्वदा। त्रिसुष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृतरूपान्ते जगतोऽस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महासुरी प्रकृतिस्तं च सर्वस्य गुणत्रये विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीश्वरीश्वरी स्तौरि स्तं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापणी बाणा भुषुण्डी परियुगायुधा सौम्या सौम्यतरा श्रेष्ठ सौम्येभ्यः स्तुतिसुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसुतवाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् शोभिनिद्रावसन्निहिता कस्त्वां स्तोतुमिहेश्वर विष्णु शरीरग्रहणामहमीशान एव च
कारितास्ते तोतस्ताङ्गस्तो दुशक्तिमान् भवेत् सात्वमित्तं प्रभावै स्वैरुदारैर्देवि संसुता मोहयितोदरादरशावसरौ मधुकैटभौ प्रबोधन्य जगत्स्वामी नीयतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ षोडशमातृभ्यो नमः श्रियाद्यावायितसप्तकृतमातृभ्यो नमः शकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि धूपम् आघ्रापयामि वनस्पतिरसोद्भूतो गन्धाद्यो गन्ध उत्तम आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साज्यं च वर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः धूपम् आघ्रापयामि प्रत्यक्षदीपकं दर्शयामि आचमनीयं जलं समर्पयामि अमृतमात्रेण नैवेद्यम् ॐ नाभ्या आसीदन्तरिक्षगो शीर्षणोर्द्यौः समावर्ततापतिभ्यां भूमृदिशः श्रोत्रार्थधा लोकां अकल्पयन् षोडशमातृभ्यो नमः श्रियाद्यावायितसप्तकृतमातृभ्यो नमः नैवेद्यं निवेदयामि सत्येन वर्तेन परिखिञ्चामि अमृतोपस्तरणमसि स्वाहा धेनुमुद्रां प्रदर्श्य ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः मध्ये पानीयं समर्पयामि पुनः प्राणदा अपानदा व्यानदा व्रचोदा वरिवोदाः अन्यास्ते स्मत्तपन्तु हेतयः पावको अस्मभ्यग्गो शिवो भव पुत्रापोषाणां समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि पुनराचमनीयं जलं समर्पयामि करोदवर्तनार्थे सपुष्पचन्दनं चर्चयामि एलालवङ्गादिताम्बुलपूगिफल च समर्पयामि हिरण्यमयदक्षिणां समर्पयामि जलेन नीराजनम् इदग्गो हविः प्रजननं मे अस्तु दशवीरग्गो स्रवगणस्वस्तजे आत्मशनि प्रजा शनि पशु शनि लोक शन्यभय शनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्ता जलेन नीराजनं समर्पयामि नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वरि षोडशमातृभ्यो नमः श्रियाद्यावायित सप्तकृतमातृभ्यो नमः शरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि समख्ये देव्या धिया सन्दक्षिणयोरुचक्षसा माम आयुः प्रमोखिर्मो अहं तव वीरं विधेय तव दे विषन्द्रेषी षोडशमातृभ्यो नमः श्रियाद्यावायित सप्तकृतमातृभ्यो नमः चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि यानि गानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे यत प्रार्थयेत गौरीपदमाशुचीवेदा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोकमातरः धृतिपुष्टिस्तथा तुष्टिरात्मनः कुलदेवता गणेशेनादिकाश्येत वृद्धो पूज्याश्च षोडश श्रीश्च लक्ष्मीर्धर्मेदा स्वाहा प्रज्ञा सरस्वती माङ्गल्येषु प्रभुज्यन्ते सप्तैता कृतमातरः अत्रागच्छत भो देवा पूजिता विधिमार्गतः कुर्वन्तु कार्यमखिलं निर्विघ्नेन कृतोद्भव चरणारविन्दे नमस्कारान् समर्पयामि अम्बा शाम्भवी चन्द्रमौलिरमणा वरला उमा पार्वती काली हेमवती शिवात्रिनयनी कात्यायनी भैरवी गायत्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चिद्रूपा परदेवता भगवती महाराजराजेश्वरी भगवती राजराजेश्वर्यै पराम्बायै नमो नमः भगवती श्री जजमानस्य कुलदेव्यै नमः चरणारविन्देषु नमस्कारान् समर्पयामि अनेन कृतेन पूजनेन यथा ज्ञानेन यथा विदितोपचारैः द्रव्यैः धूपदीप नैवेद्य यथा लब्धोपचारैः पूजनाकृतेन कर्मणा षोडशमातर सहित श्रियाद्यावाहित सप्तकृतमातरः प्रीयन्तान्नमम अथ आयुष्यमन्त्रजपः आयुख्यं वर्चसि यज्ञोराय स्पोकमोद्भिदम् इदग्गो हिरण्यं वर्चसवरजैत्राय विशतादु मम न तद्रक्षाग्मुसिनपि चाश्चरन्ति देवानां मोजः प्रथमजगुश्चेतत जो विभति दाक्षायणग्गो हिरण्यग्गो सदेवे कुकृणुते दीर्घमायुः समनुके कुकृणुते दीर्घमायुः
दीर्घायुस्तौखदे गणितास्मै तवाकनम्यहम् अतोत्वं दीर्घायुर्भूत्वा शतबलेशाविरोहतात जदापदनन्दाक्षायणा हिरण्यगोधतानीकाय सुमनस्यमानाः तन्म आबन्नामि शरदारदाय जुग्माञ्जरदृष्टिर्जता सम्म इत्यायुष्य आयुष्याभिवृद्धिरस्तु कुलदेवी प्रसन्नोऽस्तु यजमानस्य गृहे लक्ष्मी स्थिरा भवतु। अथ सांकल्पविधिना नान्दिश्राद्धप्रयोगः। सत्यमो शून्यकानां विश्वेषां देवानां नान्दिमुखानाम् अद्य कर्तव्य प्रधान संकल्पोक्तकर्मांग सांकल्पिक नान्दिष्टाद्ये भोज्यां षडः क्रियताम् इति निक्षिप्य ओम तथा प्राप्नां भवन्तौ प्राप्नुवाव। गोत्राणां नान्दिमुखानां पितृपितामह प्रपितामहानां सपत्नीकानाम् अद्य कर्तव्य प्रधान संकल्पोक्तकर्मांग सांकल्पिक नान्दिष्टाद्ये भोज्यां षडः क्रियताम् इति निक्षिप्य ओम तथा प्राप्तां भवन्तौ प्राप्नुवाव। द्वितीयगोत्राणां नान्दिमुखानां मातामह प्रमातामह वृद्धप्रमातामहानां सपत्नीकानाम् अद्य कर्तव्य प्रधान संकल्पोक्तकर्मांग सांकल्पिक नान्दिश्राद्ये भोज्यां षडः क्रियताम् इति निक्षिप्य ओम तथा प्राप्तां भवन्तौ प्राप्नुवाव। पाद्यदानं सत्यमोहन्यकाः विश्वे देवाः नान्दिमुखाः इदं वह पाद्यं पादा वने जनं पादप्रक्षालनं वृद्धिः। गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः इदं वह पाद्यं पादावने जनं पादप्रक्षालनं वृद्धिः। द्वितीयगोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्धप्रमातामहाः सपत्नीकाः इदं वह पाद्यं पादावने जनं पादप्रक्षालनं वृद्धिः। संकल्पः अद्य पूर्वोच्चारत एवं ग्रह गुण गण विशेषेण विशिष्टायां शुभ पुण्यतिथौ कृतस्य कर्मणः सांगदा सिद्ध्यर्थेन सांकल्पविधिना नान्दिश्राद्धं च करिष्ये। आसनदानं सत्यवं शून्यकाः विश्वे देवाः नान्दिमुखाः इदं वह आसनम् अक्षतासनं। गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः इदं वह आसनम् अक्षतासनं। द्वितीयगोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्धप्रमातामहाः सपत्नीकाः इदं वह आसनम् अक्षतासनं। गन्धादिदानं सत्यमो सौन्यकाः विश्वे देवाः नान्दिमुखाः इदं वो गन्धाध्यर्चन यथा विभागं स्वाहा संबध्यतां वृद्धिः। गोत्राः नान्दिमुखाः जनकस्य पितृपितामह प्रपितामहाः सपत्नीकाः इदं वो गन्धाध्यर्चनदावागं स्वाहा संबध्यतां वृद्धिः। द्वितीयगोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्धप्रमातामहाः सपत्नीकाः इदं वो गन्धाध्यर्चन यथा विभागं स्वाहा संबध्यतां वृद्धिः। भोजननिष्ठैर्द्रव्यदानं सत्यमं शून्यकाः विश्वे देवाः नान्दिमुखाः युगमब्राह्मणभोजनपर्याप्तामरिष्कैभूतं किञ्चिद्धरण्यं दत्तम् अमृतरूपेण वः स्वाहा संबध्यतां वृद्धिः। गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः युगमब्राह्मणभोजनपर्याप्तामरिष्कैभूतं किञ्चिद्धरण्यं दत्तम् अमृतरूपेण वः स्वाहा संबध्यतां वृद्धिः। गोत्राः नान्दिमुखाः जनकस्य पितृपितामह द्वितीयगोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्धप्रमातामहाः सपत्नीकाः युगमब्राह्मणभोजनपर्याप्तामर्षैभूतं किञ्चिद्धरण्यं दत्तममृतरूपेण वः स्वाहा संबध्यतां वृद्धिः। शक्षीरयव मोदकदानं सत्यमं शून्यकाः विश्वे देवाः नान्दिमुखाः प्रीयन्ता। गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः प्रीयन्ता।
द्वितीयगोत्राः नादिमुखाः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्नीकाः प्रीयन्ताम् आशीर्ग्रहणम् अघोराः पितरः सन्तु सन्तु घोराः पितरः गोत्रन्नो वर्धतां वो गोत्रं दातारो नो विवर्धन्ताम् अभिवर्धन्तां वो दातारः वेदाश्च नो अभिवर्धन्तां वो वेदाः सन्ततिर्नो विवर्धताम् अभिवर्धतां वः सन्ततिः श्रद्धा च नो माव्यगमद् श्रद्धा बहुधेयं च नोऽस्तु अस्तु वो बहुधेयम् अन्नं च नो बहुवेद् भुवत्वो भुवन्नम् अतिथिंश्च लभेमहि अतिथिंश्च लभदवम् याचतारश्च नः सन्तु सन्तु वो याचितारः एषा सत्या स्वन्तेता सत्य आशिष दक्षिणादानं सत्यमोहुनिकेभ्यो विश्वेभ्यो देवेभ्यो नान्दिकेभ्यः कृतस्य नान्दिश्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षामलकयवमूलनिष्कैभूतान् दक्षिणान् दातुमहं सृजिये गोत्रेभ्यः नान्दिमुखेभ्यः माता गोत्रेभ्यः नान्दिमुखेभ्यः पितृपितामह प्रपितामहेभ्यः सपत्नीकेभ्यः कृतस्य नान्दिश्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षामलकयवमूलनिष्कैभूतान् दक्षिणान् दातुमहं सृजिये द्वितीयगोत्रेभ्यः नान्दिमुखेभ्यः मातामह प्रमातामह वृद्ध प्रमातामहेभ्यः सपत्नीकेभ्यः कृतस्य नान्दिश्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षामलकयवमूलनिष्कैभूतान् दक्षिणान् दातुमहं सृजिये नान्दिश्राद्धं सम्पन्नं सुसम्पन्नं विसर्जनं वाजे वाजे वत वाजिनो नो धने कुविप्रा अमृतारेजन्याः अस्यामतवाः पिबतमादयद्वन् तृप्ता जातपतिभिर्देवयानैः अनुव्रजनम् आमावाचुप्रसवो जगम्या देमेद्याव पृथिवी विश्वरूपे आमागन्तां पितरा मातरा चामा सोम अमृतत्वेन गम्यात हस्ते जलमादाय मया चरितेऽस्मिन् साङ्कल्पविधिना नान्दिश्राद्धेन न्यूनातिरिक्तो यो विधिः स उपविष्टब्राह्मणानां नान्दिमुखप्रसादात् सर्वः परिपूर्णोऽस्तु अस्तु परिपूर्णः अनेन साङ्कल्पविधिना नान्दिश्राद्धेन नान्दिमुखाः पितरः प्रीयन्तां वृद्धिः अद्य पूर्वोच्चार्थ एवं ग्रह गुण गण विशेषेण विशिष्टायां शुभ पुण्यतिथौ कृतस्य कर्मणः सांगता सिद्ध्यर्थे मम यजमानस्य सर्वमनैच्छितकामना सिद्ध्यर्थे मम यजमानस्य सर्वमनोकामना सिद्ध्यर्थेन नवग्रहादिदेवतानाम् आवाहनं प्रतिष्ठापनं पूजनं करिष्ये। ओम आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् ओं भूर्भुवस्वः कलिङ्गदेशोद्भव काश्यपगोत्र रक्तवर्ण भो सूर्य इहागच्छ इह तिष्ठ सूर्याय नमः सूर्यम् आवाहयामि स्थापयामि इमं देवा असपतनग्नो सुमतवां महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमामामुख्या पुत्रा मामुख्यै पुत्रामस्यै विष एकवो मीराजा सोमोऽस्माकं ब्राह्मणानाग्नुरा ओं भूर्भुवस्वः यमुना तीरोद्भव आत्रेय गोत्र शुक्लवर्ण भो सोम इहा गच्छ इह तिष्ठ सोमाय नमः सोमम् आवाहयामि स्थापयामि ओम अग्निर्मूर्धा दिवाः काकुतपतिः प्रेतव्या अयम् अपाग्मुरेताग्मुसिजिन् ओम भूर्भुवस्व अवन्ति देशोद्भव भारद्वाजगोत्र रक्तवर्ण भो भौम इहा गच्छ इह तिष्ठ भौमाय नमः भौमम् आवाहयामि स्थापयामि ओम उदुपदीय सवाग्रे प्रतिजाग्रे इदवामिष्टापूर्ते सग्गो सृजेतामयञ्च अस्मिन् सदस्ते अद्युत्तरसमिन् विश्वे देवा जजम नश्च सीदत ओम भूर्भुवस्वः मगधदेशोद्भव आत्रेयगोत्र पीतवर्ण भो बुध यागच्छ इतिष्ठ बुधाय नमः बुधम् आवाहयामि स्थापयामि बृहस्पते आदियाद्रजो अरे आद्योमदभिभातिकरातु मज्जरे जद्दीजाय च वास अरे तपराजा तातादशमा सुद्रावीणं देहि चित्रम् ओम भूर्भुवस्व सिन्धुदेशोद्भव वशिष्ठगोत्र
भारद्वाजगोत्रोत्पन्नस्य पीतवर्ण भो बृहस्पते इहागच्छ इह तिष्ठ बृहस्पतये नमः बृहस्पतिम् आवाहयामि स्थापयामि अन्नात्परिश्रुतो रसं ब्रह्मणा व्यपिभक्षधरम्बयाः सोमं प्रजापतिः रेतेन श्रियमिन्द्रियं विपानग्गो शुकरमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतम् ओम गुरुवा स्व भोजकटदेशोद्भव भार्गवगोत्र शुक्लवर्ण भो शुक्र इहागत्य युतिष्ठ शुक्राय नमः शुक्रम् आवाहयामि स्थापयामि षण्णो देवीरविष्टय आपो भवन्तु पीतय संजोरविश्रवन् ओम गुरुवा स्व सौराष्ट्रदेशोद्भव काश्यपगोत्र कृष्णवर्ण भो शनैश्चर इहागच्छ इहतिष्ठ शनैश्चराय नमः शनैश्चरम् आवाहयामि स्थापयामि कया निश्चित्रा आभुवदूति सदा कया सचिष्टाया व्रेत ओम गुरवा स्व राटिना पुरोद्भव पैठिनस गोत्र नीलवर्ण भोराहो यागच्छ यतिष्ठ राहवे नमः राहुम् आवाहयामि स्थापय केतुं गृह्णवन्न केतवे पेशो मरजा अपेशसे समूकद्भिरजायत ओम गुरुवा स्वः अंतरवेदि समुद्भव जैमिनी गोत्र धूम्रवर्ण भो केतो इहागच्छ इहतिष्ठ केतवे नमः केतुम् आवाहयामि स्थापयामि ओम गुरुवा स्वः ईश्वराय नमः ईश्वरम् आवाहयामि स्थापयामि ओम गुरुवा स्व उमायै नमः उमाम् आवाहयामि स्थापयामि ओम गुरुवा स्व स्कन्दाय नमः स्कन्दम् आवाहयामि स्थापयामि ओम गुरुवा स्व विष्णवे नमः विष्णुम् आवाहयामि स्थापयामि ओम गुरुवा स्व ब्रह्मणे नमः ब्रह्माणम् आवाहयामि स्थापयामि ओम गुरुवा स्व इन्द्राय नमः इन्द्रम् आवाहयामि स्थापयामि ओम गुरुवा स्व यमाय नमः यमम् आवाहयामि स्थापयामि ओम गुरुवा स्व कालाय नमः कालम् आवाहयामि स्थापयामि ओम गुरुवा स्व चित्रगुप्ताय नमः चित्रगुप्तम् आवाहयामि स्थापयामि ओम गुरुवा स्व अगनये नमः अगनिम् आवाहयामि स्थापयामि ओम गुरुवा स्व अधिभ्यो नमः अपः आवाहयामि स्थापयामि ओम गुरुवा स्व पृथिव्यै नमः पृथिवीम् आवाहयामि स्थापयामि ओम गुरुवा स्व विष्णवे नमः विष्णुम् आवाहयामि स्थापयामि ओम गुरुवा स्व इन्द्राय नमः इन्द्रम् आवाहयामि स्थापयामि ओम गुरुवा स्व इन्द्राण्यै नमः इन्द्राणिम् आवाहयामि स्थापयामि ओम गुरुवा स्व प्रजापतये नमः प्रजापतिम् आवाहयामि स्थापयामि ओम गुरुवा स्व सर्पेभ्यो नमः सर्पान् आवाहयामि स्थापयामि ओम गुरुवा स्व ब्रह्मणे नमः ब्रह्माणम् आवाहयामि ओम गुरुवा स्व गणपतये नमः गणपतिम् आवाहयामि स्थापयामि ओम गुरुवा स्व दुर्गायै नमः दुर्गाम् आवाहयामि स्थापयामि ओम गुरुवा स्व वायवे नमः वायुम् आवाहयामि स्थापयामि ओम गुरुवा स्व आकाशाय नमः आकाशम् आवाहयामि स्थापयामि ओम गुरुवा स्व अश्विभ्यां नमः अश्विनौ आवाहयामि स्थापयामि ओम गुरुवा स्व वास्तुपुरुषाय नमः वास्तुपुरुषम् आवाहयामि स्थापयामि ओम गुरुवा स्व क्षेत्रपालाय नमः क्षेत्रपालम् आवाहयामि स्थापयामि ओम गुरुवा स्व इन्द्राय नमः इन्द्रम् आवाहयामि स्थापयामि ओम गुरुवा स्व अगनये नमः अगनिम् आवाहयामि स्थापयामि ओम गुरुवा स्व यमाय नमः यमम् आवाहयामि स्थापयामि ओम गुरुवा स्व नृतये नमः नृतिम् आवाहयामि स्थापयामि ओम गुरुवा स्व वरुणाय नमः वरुणम् आवाहयामि स्थापयामि ओम गुरुवा स्व वायवे नमः वायुम् आवाहयामि स्थापयामि ओम गुरुवा स्व सोमाय नमः सोमम् आवाहयामि स्थापयामि ओम गुरुवा स्व ईशानाय नमः ईशानम् आवाहयामि स्थापयामि ओम गुरुवा स्व ब्रह्मणे नमः ब्रह्माणम् आवाहयामि स्थापयामि ओम गुरुवा स्व अनन्ताय नमः अनन्तम् आवाहयामि ओम मानो ज्योतिर्जुगदामादिस्य बृहस्पतिर्जन्यामि मन्तानो तवारिष्ठं यज्ञो समीमं ददा विश्वे देवास इह मादयन्तामों प्रतिष्ठ ओम गुरुवा स्व आदित्याद्या वैतग्रह मंडल देवता सहित अधिपति प्रत्यादि पंचलोकपाल दशदिक्पाल सहित वास्तुपुरुष क्षेत्रपाल सुप्रतिष्ठिताः वरदाः भवत नवग्रहादिदेवताभ्यो नमः पादयोः बाध्यं समर्पयामि हस्तयोः अर्घं समर्पयामि मुखे आचमनीयं जलं समर्पयामि सर्वाङ्गेषु स्नानीयं जलं समर्पयामि पुनराचमनीयं जलं समर्पयामि अथ पञ्चामृतस्नानं पयोदधिकृतं चैव मधुचा शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धाचमनीयं जलं समर्पयामि
वस्त्रोपवस्त्रे समर्पयामि। ॐ जुवासुवासाः परिवीत आगात्सौ श्रेयान् भवति जायमानः तन्दीरासः कवचोन्नयन्ति स्वाद्यो मनसा देवयन्तः। नवग्रहादिदेवताभ्यो नमः। वस्त्रोपवस्त्रे समर्पयामि। आचमनीयं जलं समर्पयामि। गन्धपुष्पम् नवग्रहादिदेवताभ्यो नमः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिज्ञो सर्वत्सप्रतवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदग्नो सर्वञ्जतभूतं च भाव्यं उतामृतदर्शियेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पूरुकः पादोऽस्य विषवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुकः पादोऽस्येह भवत् पुनः ततो व्यकमङ्गविक्रामत्साशनान् शने अभि ततो विराडजायत विराजो अधिपूरुकः स जातो अत्यर्च्यत पश्चात् भूमिमतो पुरः तस्माज्जन्यात् सर्वहुतारेचाः शामानि जज्ञिरे छन्दाग्नुषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जज्ञिरे तस्माज्जाता अजावयः तञ्जज्ञम्बरेः किप्रौक्षन् बुरुघं जातमग्रतः तेन देवा अयजन्त साध्यरेखयश्च जे। ॐ गुरवस्व सूर्याय नमः। सूर्यं पूजयामि। सोमाय नमः। सोमं पूजयामि। भौमाय नमः। भौमं पूजयामि। बुधाय नमः। बुधं पूजयामि। बृहस्पतये नमः। बृहस्पतिं पूजयामि। शुक्राय नमः। शुक्रं पूजयामि। शनैश्चराय नमः। शनैश्चरं पूजयामि। राहवे नमः। राहुं पूजयामि। केतवे नमः। केतुं पूजयामि। नवग्रहादि अधिपति प्रत्यादि पंचलोकपाल दशदिक्पाल वास्तुपुरुषक्षेत्रपालाय नमः। दशदिक्पालाय नमः। शकलोपचारार्थेन एकतन्त्रेण गन्धाक्षतपुष्पाणि समर्पयामि। पूजयामि। नमस्कारान् निवेदयामि। धूपम् आग्रापयामि। वनस्पतिरसोद्भूतो गन्धाद्यो गन्ध उत्तम आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साज्यं च वर्तिसंयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यदिमिरापः धूपम् आघ्रापयामि प्रत्यक्षदीपकं दर्शयामि आचमनीयं जलं समर्पयामि अमृतमात्रेण नैवेद्यम्। ॐ नाभ्या आसीदन्तरिक्षगो शीर्षणोर्द्यौः समावर्तता पदभ्यां भूमृतिशाः श्रोत्रार्थथा लोकां अकल्पयन्। नवग्रहादिदेवताभ्यो नमः। नैवेद्यं समर्पयामि। सत्येन वर्तेन परिखिञ्चामि। अमृतोपस्तरणमसि स्वाहा धेनुमुद्रां प्रदर्श। ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनः प्राणदा पानदा व्यानदा व्रचोदा परिबोधाः अन्यास्ते स्मत्तपन्तु हेतयः पावकोऽस्मभ्यग्गुं शिवो भव। उत्तरापोषाणां समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। पुनरास्मनीयं जलं समर्पयामि। करोदवर्धनार्थे सपुष्पचन्दनं तर्जयामि।
एलालवङ्गादिताम्बुलपूगिफल च समर्पयामि हिरण्यमयदक्षिणां समर्पयामि जलेन नीराजनम् इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं स्रवगणग्गुसुमस्तजे आत्मशनि प्रजा शनि पशु शनि लोक शन्यभय शनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्तजलेन नीराजनं समर्पयामि नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर नवग्रहादिदेवताभ्यो नमः चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे अथ प्रार्थयेत ब्रह्मा मुरारी स्त्रिपुरान्तकारी भानो शशि भूमिसुतो बुधश्च गुरुश्च शुक्रश्च निराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु चरणारविन्देषु नमस्कारान् समर्पयामि अनेन कृतेन पूजनेन यथा ज्ञानेन यथा विहितोपचारैः द्रव्यैः पूजना कृतेन कर्मणा भगवते श्री आदित्याद्यावायित ग्रहमण्डलदेवताः प्रीयन्तान्न मम तत्सद्ब्रह्मार्पणमस्तु अद्य पूर्वोच्चार्ते एवं ग्रह गुणगणविशेषेण विशिष्टायां शुभपुण्यद्धौ प्रधान संकल्पितकार्यसिद्ध्यर्थेन रुद्रकलशदेवतानाम् आवाहनं प्रतिष्ठापनं पूजनं करिष्ये असंख्याता सहस्राणि जे रुद्रा अधिभूम्याम्ब ते काग्सहस्रयोजनेव धन्व नितन्मसि ॐ हुर्वस्वः असंख्यातरुद्राय नमः आवाहयामि स्थापयामि सकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि वरकमोऽस्मि समानाना मुद्यतामिव सूर्यः हिमन्तमपि तिष्ठामि जोमाकश्चाभिदासति आसनार्थे अक्षतारिं समर्पयामि असंख्यातरुद्राय नमः पादयोः पाद्यं समर्पयामि हस्तयोः रघं समर्पयामि मुखे आचमनीयं जलं समर्पयामि सर्वाङ्गे सुस्नानीयं जलं समर्पयामि पुनराचमनीयं जलं समर्पयामि पञ्चामृतैष्णानां पयोदधि कृतं चैव मधु च शर्करायुतं पञ्चामृतं जानीतं स्नानार्थं प्रतिगृह्यताम् असंख्यातरुद्राय नमः पञ्चामृतैष्णानं समर्पयामि पञ्चामृतैष्णानान्तरेण शुद्धोदक्ष्णानं शुद्धास्मनीयं जलं समर्पयामि वस्त्रोपवस्त्रे समर्पयामि जुवासुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः तन्दीरासक्कवच उन्नयन्ति स्वाध्यो मनसा देवयन्तः वस्त्रोपवस्त्रे समर्पयामि आस्मनीयं जलं समर्पयामि गन्धपुष्पम् ॐ अहिरिव भोगैः व्रजेति वाहुञ्जाय हेदिं परिवादमानः हस्तगनो विषवावयूनानि विद्वान् पुमान् पुमाग्गुंसं परिपातु विश्वतः असंख्यातरुद्राय नमः शकलोपचारार्थेन एकतन्त्रेण गन्धाक्षतपुष्पाणि समर्पयामि धूपम् आघ्रापयामि वनस्पतिरसोद्भूतो गन्धाद्यो गन्ध उत्तम आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् साज्जञ्जवर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः धूपम् आघ्रापयामि प्रत्यक्षदीपकं दर्शयामि अमृतमात्रेण नैवेद्यम् ॐ नाभ्या आसीदन्तरिक्षगोषीषुणोर्द्यौः समावर्तत पदभ्यां भूमृतिशाः श्रोत्रार्थधा लोकाः अकल्पयन्न सत्येन वर्तेन परिखिञ्चामि अमृतोपसृणवसि स्वाहा धेनुमुद्रां दर्श्य ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः मध्ये पानीयं समर्पयामि पुनः प्राणदा पानदा व्यानदा व्रचोदा परिवोदाः अन्यास्ते अस्मत्तपन्तु हेदयः पावको अस्मभ्यग्गुं शिवो भव पुत्रापोषाणां समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि पुनरास्मनीयं जलं समर्पयामि करोदवरदनार्थे सपुष्पचन्दनं जर्जयामि एलालवङ्गादिताम्बुलपूगिफल च समर्पयामि हिरण्यमयदक्षिणां समर्पयामि जलेन नीराजनं
इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं स्रवगणकुस्वस्तये आत्मशनि प्रजा शनि पशु शनि लोकशन्यभयशनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतोऽस्मा सुदत्तजलेन नीराजनं समर्पयामि नानासुगन्धिपुष्पाणि यदा कालोद्भवानि च पुष्पाञ्जलिरवया दत्ता गृहाण परमेश्वर तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे अथ प्रार्थयेत ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे शूरशशाङ्कवन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजराव्याधिपीडितं कर्मबन्धनैः चरणारविन्देषु नमस्कारान् समर्पयामि अनेन कृतेन पूजनेन यथा ज्ञानेन यथा मिलितोपचारैः द्रव्यैः पूजनाकृतेन कर्मणा असङ्ख्यातरुद्राः प्रियन्तान्न मम मृत्युञ्जय महादेव की जय। अद्य पूर्वोच्चार्थ एवं ग्रह गुण विशेषेण विशिष्टायां शुभपुण्यद्धौ कृतस्य कर्मणः सांगता सिद्ध्यर्थेन मम यजमानस्य जन्मकुण्डल्यां लग्नकुण्डल्यां गोचरकुण्डल्यां स्थित राहु केतु जनितपीडा उपशमनार्थं कालसर्पदोषनिवारणार्थं च अनन्तादि नवनागानाम् आवाहनं प्रतिष्ठापनं पूजनं करिष्ये। ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनुजे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः। ओम भूर्भुवः अनन्ताय नमः अनन्तम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः तक्षकाय नमः तक्षकम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः कुलिशाय नमः कुलिशम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः कर्कोटकाय नमः कर्ककोटकम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः पद्माय नमः पद्मम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः महापद्माय नमः महापद्मम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः शङ्खपालाय नमः शङ्खपालम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः धर्तराष्ट्राय नमः धर्तराष्ट्रम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः तक्षकाय नमः तक्षकम् आवाहयामि स्थापयामि। ओम भूर्भुवः स्वः कालियाय नमः कालियम् आवाहयामि स्थापयामि। मनोज्योतिर्जोगदामाजस्य बृहस्पतिर्जन्यामि मन्तानोत्वरिष्ठन् यज्ञो समिमन्दधातु विश्वे देवास इह मादयन्तामों प्रति सुप्रतिष्ठिताः वरदाः भवत। अनन्तादि नवनागेभ्यो नमः। पादयोः पाद्यं समर्पयामि हस्तयोः अर्घं समर्पयामि मुखे आचमनीयं जलं समर्पयामि सर्वाङ्गेषु स्नानीयं पुनराचमनीयं जलं समर्पयामि। अथ पञ्चामृतस्नानं पयोदधिकृतं चैव मधु च शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां। पञ्चामृतस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धाचमनीयं जलं समर्पयामि। ओम अद्य पूर्वोच्चारित एवं ग्रह गुण गण विशेषेण विशिष्टायां
शुभपुण्यतिथौ कृतस्य कर्मणः सांगता सिद्ध्यर्थेन कालसर्पदोषशान्तिकर्मणः सांगता सिद्ध्यर्थेन शिल्पा मनीष सरदा कश्यपगोत्रोत्पन्नस्य यजमानस्य कुण्डलीमध्ये कालसर्पदोषनिवारणार्थेन रजत नागदानञ्च यजमानस्य करिष्ये। ये थाली खाली करी आओ। अद्य पूर्वोच्चार्ध एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ बोपय्या शिवागोत्रोत्पन्नस्य यजमानस्य कुण्डली मध्ये कालसर्पदोषनिवारणार्थेन रजत नागनागिन्याः रजतदानञ्चमहं करिष्ये। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ शिविका जैन बंसलगोत्रोत्पन्नस्य यजमानस्य द्वारा यजमानस्य कुण्डलीमध्यायां कालसर्पदोषनिवारणार्थेन रजतनागनागिन्याः दानञ्च करिष्ये। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ अंबिका बाठिया कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा यजमानस्य कुण्डली मध्ये कालसर्पदोषनिवारणार्थेन रजतनागनागिन्याः दानञ्च यजमानन्दर करिष्ये। कृतस्य कर्मणः सांगता सिद्ध्यर्थेन यल्लप्रगड़ा वेंकट लक्ष्मी नरसिंह रवितेजा शर्मा भारद्वाज गोत्रोत्पन्नस्य यजमानस्य द्वारा यजमानकुण्डली मध्ये कालसर्पदोषनिवारणार्थेन रजत नागनागिन्याः दानञ्च करिष्ये। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ नितिनगुप्ता अत्रिगोत्रोत्पन्नस्य यजमानस्य कुण्डली मध्ये कालसर्पदोष निवारणार्थेन रजतनागनागिन्याः दानञ्च करिष्ये। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ हीरेन वीरेन्द्र चोकसी कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा यजमानकुण्डली मध्ये कालसर्पदोषनिवारणार्थेन रजतनागनागिन्याः दानं करिष्ये। पद्मप्रिया विश्वामित्र अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ पद्मप्रिया विश्वामित्र गोत्रोत्पन्नस्य यजमानस्य द्वारा कालसर्पदोष निवारणार्थेन रजतनागनागिन्याः दानञ्चमहं करिष्ये। ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्म विष्णु रुद्रार्षियः ऋगिर्षामानि छन्दांसि परा प्राणशक्तिः आं बीजं ह्रीं शक्तिः क्रों कीलकम् आसु नागनागिन रजित मूर्तीनां प्राण प्रतिष्ठापने विनियोगः
ॐ आं ह्रीं क्रों यं रं लं वं शं सं सं ॐ ॐ शं सं हंसारीं ॐ आं ह्रीं क्रों आसां नागनागिन रजतमूर्तीनां प्राणा इह प्राणाः ॐ आं ह्रीं क्रों यं रं लं वं शं सं सं ॐ ॐ शं सं हंसारीं ॐ आं ह्रीं क्रों आसां नागनागिन रजतमूर्तीनां जीवा इह स्थिताः ॐ आं ह्रीं क्रों यं रं लं वं शं सं सं ॐ ॐ शं सं हंसारीं ॐ आं ह्रीं क्रों आसां नागनागिन रजतमूर्तीनां सर्वेन्द्रियाणि ॐ आं ह्रीं क्रों यं रं लं वं शं सं सं ॐ ॐ शं सं हंसारीं ॐ आं ह्रीं क्रों आसां नागनागिनमूर्तीनां सर्वेन्द्रियाणि वाङ्मनस्तश्चक्षुः श्रोत्रजिह्वाघ्राणपाणिपायपायुपस्थानि इहैवागत्य शिकञ्चिरं दुष्टुं दुःस्वाहा प्रणवस्य पञ्चदशावृत्तिः कृत्वा ॐ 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 गर्भाधानं पुंसवनं सीमन्तोन्नयनं ततः जातकर्माभिधानं च निष्क्रमाप्राशनं क्रम चूडोपनयनौ वेदव्रतानां च चतुष्टयन् गोदानमेकलोन्मोको विवाहः षोडशक्रियाः षोडशसंस्काराः सम्पद्यन्तां मनोजूतृजुगदामादिस्य बृहस्पतिर्जन्यमिमन्दनोत्तरिष्ठन्यज्ञो समिमं ददातु विश्वे देवास इह मादयन्तामों एक वै प्रतिष्ठा नाम यज्ञो यत्रैतेन जजन्ते सर्वमेव प्रतिष्ठितं भवति सुप्रतिष्ठिताः वरदाः भवत नागनागिन्येभ्यो नमः पादयोः पाद्यं समर्पयामि हस्तयोः रघं समर्पयामि मुखे आचमनीयं जलं समर्पयामि सर्वाङ्गेषु स्नानीयं जलं समर्पयामि पुनराचमनीयं जलं समर्पयामि पञ्चामृतस्नानं परिकल्पयामि ॐ पञ्चर्द्याः सर्वतीमभियन्ति शिशोदतः सर्वती तु पञ्चदाशो देशे भवत्सरितपयोतिगुञ्चैव मधु च शर्करायुधं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां पञ्चामृतस्नानान्तरेण शुद्धोदक्ष्णानं शुद्धाचमनीयं जलं समर्पयामि स्नानशालायां सकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि अभिषेकं समारभेत हरिः ॐ नमस्ते रुद्रमन्यबहुदोदहिखवे नमः बाहुव्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वा शन्तमया गिरिशन्ताभिजाकशीः दामिखुङ्गिरिशन्तहस्ते बिभिर्स्तवे शिवाङ्गिरितृताङ्कुरुमाग्नोतिः पुरुगञ्जगता शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविजगदैक्ष्मग्नो सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिगगायुश्च सर्वाण्यं भयं सर्वाश्च जातु धान्यो नराजीवरासु वा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जयतेनग्नो रुद्रा अभितो दिशुक्षिताः सदृशो वैखाग्हेड इमहे असौजो वस्रपतिनीलग्रीवविलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदाहार्जः सदष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अतोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनुस्तमुभयोरात्न्योर्ज्यं जाश्चते हस्तैघवः परात भगवो वपा विद्यन्दनुः कप्रदिनो विशल्यो बाणवा उत अनेसन्नस्य ज इघव आभूरस्य निघङ्गदिः जातेः तन्मेष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतुस्तमैक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान्वर्णक्तु विश्वतः अतो ज इकुजस्तवारे अस्मन्निदेहितं वा अवदत्यधनुष्वग्गो सहस्राक्षषदे हुदे निशिर्जशल्यान मुखा शिवो नः सुमना भव नमस्त आयुधायान तथा यदुष्णवे उभाभ्यामुदते नमो बाह्व्यन्तवधन्वने मानो महन्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो वदीः पितरं मोदमातरं मानः प्रियास्तन्वोर्द्ररीरिकः मानस्तोके तनये मान आयुगिमानो गोकुमानो अश्वेकुरीरिकः मानो वीरानुद्रभामिनो वदीरेह विगमन्तः
शतमितवाहवामहे द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरा लोकदयः शान्तिः वर्धपतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सुशान्तिर्भवतु अमृताभिषेकोऽस्तु अस्तु अमृताभिषेकः अनन्तादिनवनागेभ्यो नमः अभिषेकस्नानं समर्पयामि वस्त्रोपवस्त्रे समर्पयामि आचमनीयं जलं समर्पयामि जुवासुवासाः परिवीत आगात्सौ श्रेयान् भवति जायमानः तन्दीरासक्वय उन्नयन्ति स्वाध्यो मनसा देवयन्तः अनन्तादि नवनागेभ्यो नमः नानापरमल सौभाग्यमङ्गलद्रव्याणि अहिरिव भोगैः प्रजयति बाहुञ्जाय हेतिं परिपादमानः तस्तो नो विषुभावयूनान् विद्वान् पुमान् पुमाग्गुसं परिपाद विश्वतः देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यां देहि यशं देहि सर्वान् कामौष देहि मे अनन्तादि नवनागेभ्यो नमः शकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि अनन्तादि नवनागेभ्यो नमः शकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि ओं भूर्भुवस्व अनन्ताय नमः अनन्तं पूजयामि ओं भूर्भुवस्व वासुकये नमः वासुकिं पूजयामि ओं भूर्भुवस्वः तक्षकाय नमः तक्षकं पूजयामि ओं भूर्भुवस्वः कर्कोटकाय नमः कर्कोटकं पूजयामि ओं भूर्भुवस्वः पद्माय नमः पद्मं पूजयामि ओं भूर्भुवस्व महापद्माय नमः महापद्मं पूजयामि ओं भूर्भुवस्वः शङ्खपालाय नमः शङ्खपालं पूजयामि ओं भूर्भुवस्वः धृतराष्ट्राय नमः धृतराष्ट्रं पूजयामि ओं भूर्भुवस्वः तक्षकाय नमः तक्षकं पूजयामि ओं भूर्भुवस्वः कुलिकाय नमः कुलिकं पूजयामि ओं भूर्भुवस्वः कालियाय नमः कालियं पूजयामि शकलोपचारार्थेन गन्धाक्षतपुष्पाणि समर्पयामि धूपम् आघ्रापयामि वनस्पतिरसोद्भूतो गन्धाद्यो गन्धोत्तम आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साज्यं च वर्तिसंयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः धूपम् आघ्रापयामि दर्शयामि दीप अमृतमात्रेण नैवेद्यं निवेदयामि अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ शिल्पा मनीष सरदा कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ प्रवीण चंद्रन सोन विष्णुगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ शिविकाजेन बंसलगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ उत्पलेन्दु सरकार अनादि गोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि निर्णय गोयल गोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि अंबिका बांठिया कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि
हीरेन वीरेन्द्रचोकसी कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि। ಶಿವರಾಮ ಕೃಷ್ಣಾರೆಡ್ಡಿ ಗುಜ್ಜುಲ ಚಿಲುಕನೂರಿ ಗೋತ್ರೋತ್ಪನ್ನस्य ಯಜಮಾನस्य द्वारा नैवेद्यं समर्पयामि। अभिषेक प्रदीप पावले कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा नैवेद्यं समर्पयामि। एक और सकल यजमानस्य द्वारा नैवेद्यं समर्पयामि। इसके बाद ओम नाभ्या आसीदन्तरिक्षगो शीर्षणोर्द्यौः समावर्तत प्रतिभ्यां भूमृदिशः श्रोत्रार्थथा लोकान् अकल्पयन् अनन्तादिनवनागेभ्यो नमः। नैवेद्यं निवेदयामि। नाभ्य आसीदन्तरिक्षगो शीर्षणोर्द्यौः समावर्तत प्रतिभ्यां भूमृदिशः श्रोत्रार्थथा लोकान् अकल्पयन् सत्येन वर्तेन परिकिञ्चामि। अमृतोपस्तरणमसि स्वाहा। धेनुमुद्रां प्रदर्श्य ओं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनः प्राणदा पानदा व्यानदा प्रचोदा परिबोधा अन्यास्ते स्मत्तपन्तु हेतजः। पावकोऽस्मभ्यग्नो शिवो भव। उत्तराभूषाणां समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। पुनरास्मनीयं जलं समर्पयामि। करोदवर्धनार्थे स पुष्पचन्दनं चर्चयामि। एलालवङ्गादिताम्बूलपूगिफल च समर्पयामि। वस्त्रम् अद्य पूर्वोच्चार्थ एवं ग्रह गुणगणविशेषेण विशिष्टायां शुभपुण्यतिथौ शिविका जैन बंसलगोत्रोत्पन्नस्य यजमानस्य द्वारा वस्त्रोपवस्त्रे समर्पयामि। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगणविशेषेण विशिष्टायां शुभपुण्यतिथौ अंबिका बाठिया कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा वस्त्रोपवस्त्रे समर्पयामि। अद्य पूर्वोच्चार्थ एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ अभिषेक प्रदीप पावले कश्यपगोत्रोत्पन्नस्य यजमानस्य द्वारा भगवते श्री वस्त्रोपवस्त्रे समर्पयामि। ओम जुवा सुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः तन्दीरासक्कवच उन्नयन्ति स्वाद्यो मनसा देवयन्तः वस्त्रोपवस्त्रे यज्ञोपवीतं नैवेद्यं सकलपूजार्थे मन्त्रपुष्पं समर्पयामि। धूपम् आघ्रापयामि। दीपं दर्शयामि। नैवेद्यं समर्पयामि। जलेन नीराजनम् इदग्गो हविः प्रजननं मे अस्तु दशवीरग्गो सर्वगणग्गु सुमस्तजे आत्मशनि प्रजा शनि पशु शनि लोक शन्य भय शनि अग्निः प्रजां बहुलां मे करोत्तन्नं वयोरेतोऽस्मासु दत्त। जलेन नीराजनं समर्पयामि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च
पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे चरणारविन्देषु नमस्कारान् समर्पयामि अथ ध्यानम् अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं शङ्खपालं धर्तराष्ट्रं दक्षगङ्गालियं तथा एतानि नवनामानि नागानां च महात्मनः सायङ्कालः पठेन्नित्यं प्रातः कालाभिषेकतः विषाद्भयं नास्ति सर्वत्र विजयी भवेत् चरणारविन्देषु नमस्कारान् समर्पयामि अनेन कृतेन पूजनेन यथा ज्ञानेन यथा मिलितोपचारैः द्रव्यैः पूजनाकृतेन कर्मणा अनन्तादि नवनागाः प्रीयन्तान्न मम तत्सद्ब्रह्मार्पणमस्तु नमः पार्वतीपतये हर हर महादेव हर अद्य पूर्वोच्चार्थ एवं ग्रहगुणगणविशेषेण विशिष्टायां शुभपुण्यदौ कृतस्य कर्मणः सांगता सिद्ध्यर्थेन अनन्तादिनवनागानां प्रसन्नता सिद्ध्यर्थेन नवग्रहादिदेवतानां प्रसन्नता सिद्ध्यर्थेन होमं करिष्ये। हरि ओं गणानन्वा गणपतिगुं हवामहे प्रियाणान्वा प्रियपतिगुं हवामहे नान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भदमत्वमजासि गर्भदम् स्वाहा अम्बे अम्बिकें बालिके नमानयति कशन शत्रुवगः सुभद्रिकां काम्पीलवासिनीं स्वाहा ओमाकृणेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रते देवो जातिभुवनानि पश्यन्न स्वाहा ॐ इमं देवा असपन्नगो सोपदवं महते क्षत्राय महत्
ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमामा मुख्या पुतरामा मुख्यै पुतरामस्यै विषये कवो मे राजा सोमोऽस्माकं ब्रह्मणानाग्गुरा स्वाहा ओम अग्निर्मूर्धा दिवः ककुत्पति पृथिव्या अयं वा अपागुरे ताकुसिजिन्वत् ओम स्वाहा ओम उद्पदीय सवाग्ने प्रतिजाग्रे हित्वामिष्टापूर्ते सग्गुं सृजेतामयञ्च अस्मिन् सदस्ते अद्युत्तरसमिन्न विषवे देवा जजमानश्चसीत् स्वाहा बृहस्पते अधियद्रजो हरेहाद्युमतभिवातिकरतो मज्जने जड्डीजाय च वासरे तपराजा ततद्रवा सुद्रवि देहि चित्रं स्वाहा ओम अन्नात्वर्श्रुतो रसं ब्रह्मणाभ्यभिवक्षतरम्बय सोमं प्रजापतिरेतेन श्रियमिन्द्रियं विपानक शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु स्वाहा ओम शन्नो देवीरविषय आपो भवन्तु संजोरविश्रवन्तु नः स्वाहा ओम कया निश्चित्र आपुवधूति सदा वृतः स कया सशिष्टया वृता स्वाहा ओम केतुं गृह्णवन्न केतवे पेशो वरजा अभे समुखद्विरजायता स्वाहा ओम बृहस्पते अतियदर्जो अरे आद्यो मदभिवातिकरतो मज्जने गो जद्दीजाय च वसारे तपराजा तथा धर्मा सुद्रविडं देहि चित्रं स्वा ओम ग्रह ऊर्जा हुतयो व्यन्दो विप्रायमतिम्बादेकां विषप्रियाणां वोहमिकामूर्जग्गो समग्र भूमुवया मग्रहीतो सिन्द्राय तवा जुष्टं गृह्णाम्येकतेजो निरिन्द्राय तवा जुष्टतमं स्वाहा असंज्ञाता सहस्राणि ते रुद्रा अधिभूम्यं ते गाग्नु सहस्रयोजने वदन्व नितन्वसि स्वाहा ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा नमोस्तु सर्पेभ्यो जे के च पृथिवी मनु जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः स्वाहा अनेन कृतेन होमेन अनंतादि नवनागाः प्रीयन्तान्नमः कृतस्य कर्मणा सांगता सिद्ध्यर्थे वसोर्धारा समन्वितं पूर्णाहुतिहोमञ्चमहं करिष्ये ओम पूर्णादरवे परापतासु पूर्णा पुनरापता वसने वव्विकरीण वा एकामूरजग्गो शतकरतो स्वाहा इदमगनये नमः वसो पावितरामाशि शतधार वसो पावितरामाशि सहस्रधारं देवसवा सविता पुनादुवसो पावितरेण शतधारे ढसुपवा कामदुक्षः स्वाहा श्रद्धां मेधां यशप्रज्ञां विद्यां पुष्टिं श्रियं बलं तेज आयुष्यमारोग्यं देहि मे हव्यवाहन चरणारविन्देषु नमस्कारान् समर्पयामि अनया कृतया होमायाः भगवते श्री अनन्तादिनवनागाः प्रियन्तान्नमः अथ आरार्तिक्यम् कपूर जला ओम इदग्गुं अवि प्रजननं वे अस्तु दशवीरग्गुं सर्वगणग्गुतवस्ताय
आत्मशनि प्रजा शनि पशु शनि लोक शन्यभय शनि अग्निः प्रजां बहुलां मे करोत्तवन्नं पयोरेतो अस्मासु दत्त आरात्रिपार्थिवग्मुरजः पितुर्परायिदामभिः दिवः सदाग्मुषि बृहति वितिष्ठस आत्वेकं वर्तते तमः कर्पूरगौरं गरुडावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि सहितं नमामि जलेन शीतलीकरणं पुष्पै देवाभिवन्दनम् आरोग्ये आत्माभिवन्दनं देवं दद्यात् आत्मकल्याणार्थे स्वयं गृहीत्वा मन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमय जन्तदेवास्थानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सदन्द्र यत्र पूर्वे साध्याः सन्ति देवाः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नानासुगन्ध्यपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर अनन्तादिनवनागेभ्यो नमः चरणारविन्देषु मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे अत प्रार्थयेत त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविडं त्वमेव सर्वं मम देव अनन्तादिनवनागेभ्यो नमः चरणारविन्देषु नमस्कारान् समर्पयामि अनेन कृतेन होमाकृतेन पूजाकृतेन कर्मणा भगवते श्री अनन्तादिनवनागाः प्रियन्तान्न मम आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतः सुखसम्पत्ति पुण्योऽहं तव दर्शनात् यस्य स्मृत्या जनामोक्त्या तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सन्ध्यो वन्दे तमुच्युतम् आकाशात् पतितैतो यथा गच्छति सागरं सर्वदेवं नमस्कारं केशवं प्रतिगच्छति नमः पार्वतीपतये हर हर महादेव हर गजानन्द गणपति महाराज की जगदम्बे मात की नागचंद्रेश्वर भगवान की सिद्धेश्वर महादेव की अवंतिकानाथ की नमः पार्वतीपते हर हर महादेव हर तत्सद्ब्रह्मार्पणमस्तु विष्णवे नमो विष्णवे नमः। सभी को देवधाम की ओर से सभी यजमानों को जय श्री महाकाल। आज हमने छिपरा जी के तट पर बैठकर पंचमी तिथि के अंदर भगवान काल सर्प दोष, जो यजमानों की कुंडली में जो काल सर्प दोष बनता है, इसके द्वारा नाना प्रकार के पीड़ाएं होती है। राहु और केतु आदि की जो पीड़ाएं होती है वो काल सर्प दोष के कारण बनती है। इसका निवारण के लिए हमने आज जो है छिपरा जी के तट पर सिद्ध वट पर सिद्ध तीर्थ क्षेत्र में, अवंतिका तीर्थ क्षेत्र में आज हमने ये जो पूजन किया है, इसके द्वारा यजमानों का कल्याण होवे, सभी यजमान सभी मनोकामनाएं पूर्ण होवे, सभी यजमानों की जो भी इच्छाएं हैं वो सर्व पूर्ण होवे, ऐसी हम भगवान महाकाल से प्रार्थना करते हैं। सादर सभी को जय श्री महाकाल, जय माता जी।